राधाकृष्णमूर्तशर्मणामधैर्यस्य श्रीमान् श्रीवतः बिडिबालगोत्रस्य सत्यनारायणनामधैर्यस्य बिडिबालगोत्रायाः वेङ्कटरामलक्ष्मीनामधैर्यायाः अर्णोणगोत्रस्य वेङ्कटरामब्रह्मनामधैर्यस्य हरदसगोत्रस्य वेङ्कटलक्ष्मीनरसिंहसुब्रह्मण्यप्रसादनामधैर्यस्य धर्मपत्नीसमेतस्य हरदसगोत्रस्य वेङ्कटसुब्बारावशर्मणामधैर्यस्य धर्मपत्नीसमेतस्य कास्पसगोत्रस्य त्रिनाथकश्यपनामधेयस्य भारद्वाजसगोत्रस्य शिवरामकृष्णशर्मणामधेयस्य धर्मपत्नीसमेतस्य धर्मपत्न्याः भारद्वाजसगोत्रायाः सूर्यवेङ्कटरम्यनामधेयायाः भारद्वाजसगोत्रस्य वेङ्कटभ्रमराम्ब भारद्वाजसगोत्रायाः वेङ्कटभ्रमराम्बनामधेयायाः कौण्डिन्यसगोत्रस्य वेङ्कटसत्यसायिनागराजकुमारनामधेयस्य धर्मपत्नीसमेतस्य कात्रसगोत्रस्य वेङ्कटविश्वनाथरघुवीरनामधेयस्य धर्मपत्न्याः कात्रसगोत्रायाः वेङ्कटकुसुमप्रियानामधेयायाः सहकुटुम्बानामानुष्याभिवृद्ध्यर्थं श्रीमान् श्रीपतः कुत्ससगोत्रस्य भास्करनामशर्मणामधेयस्य धर्मपत्नीसमेतस्य भारद्वाजसगोत्रस्य हरिहरवेङ्कटसूर्य सुब्रह्मण्या शर्मणामधेयस्य धर्मपत्नीसमेतस्य भारद्वाजसगोत्रस्य नरसिंहमूर्तिनामधेयस्य कौण्डिन्यसगोत्रस्य वेङ्कटजम्पतिनामधेयस्य धर्मपत्न्याः लक्ष्मीनामधेयायाः कौण्डिन्यसगोत्रायाः गार्गेयसगोत्रस्य सत्यनारायणनामधेयस्य गार्गेयसगोत्रायाः विजयलक्ष्मीनामधेयायाः गार्गेयसगोत्रस्य भास्करनामधेयस्य कौशिकसगोत्रस्य यज्ञेश्वरसमयाजुलशर्मणामधेयस्य काष्ठसगोत्रस्य साम्बशिवरावनामधेयस्य धर्मपत्न्यसमेतस्य धर्मपत्न्याः काष्ठसगोत्रायाः यजमानश्च सहकुटुम्बानां भारद्वाजसगोत्रस्य रामारावनामधेयस्य भारद्वाजसगोत्रायाः सावित्रीनामधेयायाः काष्ठपसगोत्रस्य पवननामधेयस्य काष्ठपसगोत्रायाः तेजस्विनीनामधेयायाः शठमर्षणगोत्रस्य सीतापतिनामधेयस्य शठमर्षणगोत्रायाः हैमापतिनामधेयायाः सवर्णसगोत्रस्य शशिधर आचार्यनामधेयस्य धर्मपत्न्याः सवर्णसगोत्रायाः शिल्पादेवीनामधेयायाः भारद्वाजसगोत्रस्य विजयकुमारनामधेयस्य धर्मपत्न्याः भारद्वाजसगोत्रायाः भारतीनामधेयायाः सहकुटुम्बानामायुष्याभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमस्थैर्यधैर्यविजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं Thank you.
వీడియోస్ నచ్చినట్టయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.